प्रारम्भः शक्यते। श्रीगुरुभ्यो नमः। सर्वेभ्यः नमस्काराः। यदविद्याविलासेन भूतभौतिकसृष्टयः तन्नौमि परमात्मानं सच्चिदानन्दविग्रहम्। वेदान्तपरिभाषाग्रन्थे कश्चन विषयः निरूपणीयः अस्ति। प्रमाकरणं प्रमाणम् इति विषयः आरब्धः। प्रत्यक्षशब्दः त्रिषु वर्तते: प्रमाणे, ज्ञाने, विषये च। प्रत्यक्षविषयः, प्रत्यक्षावृत्तिः, ततः परं प्रत्यक्षप्रमाणम् इति त्रिधा वर्तते व्यवहारः। अत्र प्रत्यक्षप्रमाणं नाम किम् इति जिज्ञासायां प्रत्यक्षप्रमाकरणत्वम् इति प्रत्यक्षप्रमाणस्य विषये व्याख्यानं जातम्। ततः परं जिज्ञासा उत्पन्ना, ज्ञानगतप्रत्यक्षत्वप्रयोजकं किम्, विषयगतप्रत्यक्षत्वप्रयोजकं किम् इति जिज्ञासा उत्पन्ना। ज्ञानगतप्रत्यक्षत्वप्रयोजकं किम्, विषयगतप्रत्यक्षत्वप्रयोजकं किम् इति ततः परं जिज्ञासा उत्पन्ना। ज्ञानगतप्रत्यक्षत्वप्रयोजकं किम् इति विषयस्तु एतावता विद्वद्भिः निरूपितमस्ति। अर्थात् वृत्त्यवच्छिन्नचैतन्यस्य योग्यवर्तमानविषयावच्छिन्नचैतन्याभिन्नत्वम् इति ज्ञानगतप्रत्यक्षत्वप्रयोजकम्। विषयगतप्रत्यक्षत्वप्रयोजकं किम् इति या द्वितीया जिज्ञासा, तद्विषये अद्य उपपादनं भविष्यति। नैयायिकानाम् अभिप्रायः कः वस्तुतः? नैयायिकाः किं कथयन्ति? चक्षुषा यदा घटस्य सन्निकर्षो भवति तदानीं घटः प्रत्यक्षः इति उच्यते। अयं घटः इत्याकारकं ज्ञानं। तत्र विषयगतप्रत्यक्षत्वप्रयोजकं किम् इति जिज्ञासायां नैयायिकाः कथयन्ति इन्द्रियजन्यज्ञानविषयत्वम् इति। इन्द्रियजन्यज्ञानविषयत्वं हि विषयगतप्रत्यक्षत्वप्रयोजकम्। इन्द्रियजन्यं ज्ञानं नाम अयं घटः इत्याकारकं ज्ञानं। तादृशज्ञाने विषयः भवति घटः, तस्मात् इन्द्रियजन्यज्ञानविषयत्वं घटे भवति इति कृत्वा घटस्य प्रत्यक्षत्वं भवति। इदमेव विषयगतप्रत्यक्षत्वप्रयोजकम् इति नैयायिकानाम् अभिप्रायः। किन्तु वेदान्तिनां मते विषयगतप्रत्यक्षत्वप्रयोजकम् इदं न। यतोहि प्रत्यक्षत्वे इन्द्रियजन्यत्वं तन्त्रं न इति खलु वेदान्तिनाम् आशयः। तर्हि इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इति एतैः कथनीयं नास्ति। तस्मात् विषयगतप्रत्यक्षत्वप्रयोजकम् इन्द्रियजन्यज्ञानविषयत्वं न इति आदौ ज्ञातव्यम्। तर्हि किं विषयगतप्रत्यक्षत्वप्रयोजकम् इति चेत्, अत्र ग्रन्थकाराः कथयन्ति घटादेर्विषयस्य प्रत्यक्षत्वं तु प्रमात्रभिन्नत्वम् इति पङ्क्तिः वर्तते। घटादेः विषयस्य प्रत्यक्षत्वं तु प्रमात्रभिन्नत्वम्। प्रमाता नाम साक्षी, प्रकाशकं चैतन्यम् इति एतावता बोद्भिः ज्ञातं स्यात्। तादृशप्रमात्रा सह घटादेः विषयस्य यदभिन्नत्वं तदेव विषयगतप्रत्यक्षत्वप्रयोजकम् इति ग्रन्थकारैः कथ्यते। विषयः घटः, तादृशघटेन सह प्रमातुः अभिन्नत्वं विषयगतप्रत्यक्षत्वप्रयोजकम् इति खलु कथितं। तर्हि किं भवति? किञ्चित् चिन्तनीयम्। यदि प्रमात्रभिन्नत्वं विषयस्य यत् तद् विषयगतप्रत्यक्षत्वप्रयोजकम्, अर्थात् विषयस्य प्रत्यक्षत्वं नाम प्रमात्रभिन्नत्वम् इति यदि उच्यते, तर्हि कथं व्यवहारः स्यात्?
विषयस्य प्रमात्रा सह अभिन्नत्वादेव अहम् अहं घटः इत्याकारकव्यवहारः स्यात्। किमर्थं? तादृशघटेन सह प्रमात्रभिन्नत्वं वर्तते इति कृत्वा अभेदः वर्तते इति कृत्वा अहं घटः इत्याकारकव्यवहारः अथवा तादात्म्येन घटवान् इत्याकारकव्यवहारः स्यात्। किन्तु व्यवहारः तथा न भवति। अहं घटं पश्यामि इति व्यवहारः वर्तते। अहं घटं पश्यामि इति व्यवहारः वर्तते इति कृत्वा प्रमात्रभिन्नत्वम् इति कथं विषयगतप्रत्यक्षत्वप्रयोजकं भवति? पश्यन्तु, अहं घटं पश्यामि इत्यत्र किं वर्तते? अहम् इति कर्ता, घटं पश्यामि इत्यत्र कर्मतया घटः भासते तत्र। तर्हि कर्तुः कर्मस्य च अवश्यं भेदानुभवः लोके प्रसिद्धः एव। इदं नास्ति इति केनापि उपपादयितुं न शक्यते। तर्हि लोके प्रसिद्धः यः भेदः सः वारयितुं नैव शक्यते। तस्मादेव अहमिमं पश्यामि इति व्यवहारः वर्तते। किन्तु विषयस्य प्रत्यक्षत्वं नाम प्रमात्रभिन्नत्वम् इति यदि भवद्भिः कथ्यते तर्हि अयं यः लोके वर्तमानः भेदानुभवः सः अनुभवन् न स्यात् खलु। अहमिमं पश्यामि इति कथं व्यवहारः स्यात्? भेदानुभवः कथम् उपपादयितुं शक्यते इति एकः प्रश्नः वर्तते। तत्र ग्रन्थकारैः लिख्यते, पङ्क्तिं पठामि। ननु कथं घटादेः अन्तःकरणावच्छिन्न चैतन्य अभेदः अहमिमं पश्यामि इति भेदानुभव विरोधात्। प्रमात्रभिन्नत्वं नाम अन्तःकरणावच्छिन्न चैतन्यस्य घटादिना सह अभेदः इति मनसि निधाय अयं प्रश्नः। अन्तःकरणावच्छिन्न चैतन्यस्य घटादिना सह ऐक्यम् इति अभिप्रायं मनसि निधाय एनं प्रश्नं करोति। प्रमातुः घटादिना सह ऐक्यम् इत्यपि अभिप्रायः कथयितुं शक्यते। एनम् अभिप्रायं मनसि निधाय अयं प्रश्नः। भेदानुभवेन सह विरोधः जायमानः खलु। भवता यदि एवं कथ्यते तर्हि भेदानुभवेन सह विरोधः जायमानः खलु। तस्मात् अहमिमं पश्यामि इति व्यवहारः त्वया कथम् उपपाद्यते इति प्रश्नकर्तुः आशयः। ननु कथं घटादेः अन्तःकरणावच्छिन्न चैतन्याभेदः अहमिमं पश्यामि इति भेदानुभव विरोधात् इति चेत् उच्यते प्रमात्रभेदो नाम न तदैक्यम् किन्तु प्रमात्रसत्ता अतिरिक्तसत्ताकत्वाभावः। तथा च घटादेः स्वावच्छिन्न चैतन्ये अध्यस्ततया विषयचैतन्यसत्ता एव घटादिसत्ता। अधिष्ठानसत्ता अतिरिक्तायाः आरोपितसत्तायाः अनङ्गीकारात् विषयचैतन्यञ्च पूर्वोक्तप्रकारेण प्रमातृचैतन्यमेवेति प्रमातृचैतन्यस्य एव घटाद्यधिष्ठानतया प्रमातृसत्ता एव घटादिसत्ता न अन्या इति सिद्धं घटादेः अपरोक्षत्वम्। ग्रन्थकाराणां पङ्क्तयः मया पठिताः। अभिप्रायः कः वर्तते अत्र? प्रमात्रभेदः इत्यस्य कः अर्थः? विषयस्य प्रमात्रा सह ऐक्यम् इत्यभिप्रायः नास्ति। प्रमात्रभेदो नाम घटादेः विषयस्य प्रमात्रा सह ऐक्यम् इत्यभिप्रायः नास्ति। तर्हि कः अभिप्रायः वर्तते? प्रमात्रभेदः इत्युक्ते प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः इति एतावान् आशयः वर्तते। विस्तरेण एतस्य उपपादनं करिष्यामि। सर्वोऽपि विषयः स्वावच्छिन्न चैतन्ये अध्यस्तः। उदाहरणार्थं घटः घटावच्छिन्न चैतन्ये अध्यस्तः इति उच्यते। एवमेव अन्तःकरणं स्वावच्छिन्न चैतन्ये अध्यस्तम्। अन्तःकरणम् अन्तःकरणावच्छिन्न चैतन्ये अध्यस्तम्। तत्र एकः नियमः अधिष्ठानसत्ता
अधिष्ठानसत्तातिरिक्तसत्तायाः आरोपितसत्तायाः अनङ्गीकारः। अर्थात् अधिष्ठानस्य या सत्ता सा एव सत्ता आरोपितस्यापि अथवा तत्र अध्यस्तस्यापि। घटः स्वावच्छिन्न चैतन्ये अध्यस्तः चेत् तत्र घटस्य अधिष्ठानं भवति चैतन्यम्, तत्र आरोपितः भवति घटः। घटावच्छिन्न चैतन्यस्य या सत्ता सा एव सत्ता घटादेः अपि। सन्घटः इत्यादि प्रतीतौ विषयीभूता इयं सत्ता। एवञ्च अधिष्ठानस्य या सत्ता सा एव सत्ता आरोपित घटादेः अपि। अधिष्ठानसत्तायाः अपेक्षया अतिरिक्ता काचित् सत्ता आरोपित घटादिषु वर्तते इति नास्त्येव व्यवहारः। अधिष्ठानस्य या सत्ता सा एव सत्ता आरोपित घटादिषु वर्तते। एवमेव अंतःकरणं स्वावच्छिन्न चैतन्ये अध्यस्तम्। तर्हि स्वावच्छिन्न चैतन्यस्य या सत्ता, अधिष्ठानभूत चैतन्यस्य या सत्ता सा एव सत्ता अंतःकरणस्यापि। अधिष्ठानसत्तापेक्षया अतिरिक्ता सत्ता अंतःकरणस्य नास्ति इति एतावता लभ्यते। तस्मात् किं जातम्? अस्माभिः प्राक् एका प्रक्रिया पठिता खलु। का प्रक्रिया? अंतःकरणं चक्षुरादिद्वारा विषयदेशं गच्छति, ततः परम् इदमन्तःकरणं विषयाकारेण परिणमते, सः एव परिणामः वृत्तिः इति उच्यते इत्यस्माभिः पठितम्। अंतःकरणं विषयदेशं प्रति गच्छति एवं खलु। घटदेशं प्रति अंतःकरणं गच्छति इति लभ्यते। तथा च किं भवति? उपाध्योः एकदेशस्थत्वम् उपधेय अभेद प्रयोजकम् इति कश्चन नियमः प्रसिद्धः। उपाध्योः एकदेशस्थत्वम् अर्थात् अंतःकरण घटयोः एकदेशस्थत्वं घटदेशस्थत्वं वर्तते। घटः तादात्म्येन घटे वर्तते, घटः तादात्म्येन घटे वर्तते, तत्रैव अंतःकरणमपि अस्ति इति लभ्यते। तस्मात् उपाध्योः घट अंतःकरणयोः घटदेशस्थत्वम् एकदेशस्थत्वं लब्धम्। उपाध्योः एकदेशस्थत्वम् उपधेय अभेद प्रयोजकम्, उपधेयभूतं चैतन्यम्। तत्र घटावच्छिन्नं चैतन्यम् अर्थात् विषयावच्छिन्नं चैतन्यम्, अत्र अंतःकरणावच्छिन्नं चैतन्यम्। विषयचैतन्यं प्रमातृचैतन्यं च, तयोः अभेदः जातः, तत् चैतन्यम् एकं जातम्। इदानीं किं जातम्? विषयावच्छिन्नं चैतन्यम् अंतःकरणावच्छिन्नं चैतन्यं च एकं जातम् इति खलु लभ्यते। तथा तावता किं भवति? विषयावच्छिन्न चैतन्ये अध्यस्तः यः घटः सः घटः अंतःकरणावच्छिन्न चैतन्येऽप्यध्यस्तः इति कथयितुं शक्यते। कुतः? विषयावच्छिन्न चैतन्यस्य अंतःकरणावच्छिन्न चैतन्यस्य च एकत्वात्। तर्हि विषयावच्छिन्न चैतन्ये अध्यस्तः घटादिः अंतःकरणावच्छिन्न चैतन्येऽप्यध्यस्तः इत्येव खलु लभ्यते चैतन्यस्य एकत्वात्। तावता किं जातम् इत्युक्ते एवं वक्तव्यं, घटादिकम् अंतःकरणावच्छिन्न चैतन्ये अध्यस्तम् इति लब्धम्, तथा च अंतःकरणावच्छिन्न चैतन्यस्य या सत्ता सा एव सत्ता घटादीनामपि। अधिष्ठानसत्तापेक्षया अतिरिक्तसत्ता तत्र अध्यस्तस्य विषयस्य नास्ति इत्युक्तं खलु। तर्हि घटः स्वावच्छिन्न चैतन्ये अध्यस्तम् इति प्रागुक्तं। घटावच्छिन्न चैतन्यम् अंतःकरणावच्छिन्न चैतन्यं च यदा एकं जातं तदानीं किं भवति? अयं घटः अंतःकरणावच्छिन्न चैतन्येऽप्यध्यस्तः इति खलु लभ्यते।
तथा सति अधिष्ठानस्य या सत्ता अर्थात अंतःकरणावच्छिन्न चैतन्यस्य या सत्ता अर्थात प्रमातुः या सत्ता सा एव सत्ता घटादीनामपि तदपेक्षया अतिरिक्त सत्ता नास्ति इत्येव लभ्यते। तथा च घटादिषु प्रमातृसत्तातिरिक्तसत्ताकत्वा भावः लब्धः। प्रमातुः या सत्ता सा एव सत्ता घटादीनामपि अस्ति इति कृत्वा प्रमातृसत्तातिरिक्तसत्ताकत्वा भावः घटादिषु लभ्यते। इदमेव विषयगतप्रत्यक्षत्वप्रयोजकम्। इदमेव घटादि विषयस्य प्रत्यक्षत्वं नाम। पुनः संक्षेपेण कथयामि अवगमनसौलभ्यार्थं। प्रमात्रभेदो नाम न तावदैक्यम् इति अभिप्रायः। परन्तु किं प्रमातृसत्ता अतिरिक्तसत्ताकत्वा भावः इत्येव अभिप्रायः। इदं कथं लभ्यते? प्रक्रियानुरोधेन लभ्यते। कथं प्रक्रिया कथमस्ति? अंतःकरणं चक्षुरादिद्वारा विषयदेशं प्रति गच्छति। तथा च उपाध्योः एकदेशस्थत्वं लभ्यते। अर्थात् घट अंतःकरणयोः एकदेशस्थत्वं लभ्यते। उपाध्योः एकदेशस्थत्वम् उपधेयाभेदप्रयोजकम्। तथा च घटावच्छिन्नचैतन्यस्य अंतःकरणावच्छिन्नचैतन्यस्य च एकत्वं लब्धम्। घटः स्वावच्छिन्नचैतन्ये अध्यस्तः, अंतःकरणं स्वावच्छिन्नचैतन्ये अध्यस्तम्। अधिष्ठानसत्तापेक्षया अतिरिक्तसत्ता आरोपितस्य नास्ति। विषयावच्छिन्नचैतन्यस्य अंतःकरणावच्छिन्नचैतन्यस्य च एकत्वात् स्वावच्छिन्नचैतन्ये अध्यस्तः घटः अंतःकरणावच्छिन्नचैतन्ये अध्यस्तः इति कथयितुं शक्यते। तथा च प्रमातुः या सत्ता सा एव सत्ता घटादीनाम् अपि इति कृत्वा प्रमातृसत्तातिरिक्तसत्ताकत्वा भावः घटादिषु लभ्यते। इदमेव घटादेः विषयस्य प्रत्यक्षत्वं नाम। एवं सर्वत्रापि उदाहरणेषु समन्वयः कर्तव्यः। घटस्य पटस्य इत्यादीनां प्रत्यक्षत्वं कथं नाम एवमेव प्रमादसत्तातिरिक्तसत्ताकत्वा भावः तत्र आनेतव्यः। इदमेव विषयस्य प्रत्यक्षत्वं नाम इति ग्रन्थकारैः कथितं। पङ्क्तिं पठामि, अवलोकयन् पश्यन्तु। प्रमात्रभेदो नाम न तावदैक्यम्, किन्तु प्रमातृसत्ता अतिरिक्तसत्ताकत्वा भावः तस्य उपपादनं कुर्वन्ति। तथा च घटादेः स्वावच्छिन्नचैतन्ये अध्यस्ततया। स्वावच्छिन्नचैतन्ये इत्यत्र स्वपदेन घटादिः स्वीकर्तव्यः। स्वं घटः स्वावच्छिन्नं चैतन्यं विषयावच्छिन्नं चैतन्यं, तत्र स्वावच्छिन्नचैतन्ये अध्यस्ततया विषयचैतन्यसत्ता एव घटादिसत्ता। कुतः? नियमं किञ्चित् कथयति। अधिष्ठानसत्ता अतिरिक्तायाः आरोपितसत्तायाः अनङ्गीकारात्। विषयचैतन्यञ्च पूर्वोक्तप्रकारेण प्रमातृचैतन्यमेव। पूर्वोक्तप्रकारेण इत्युक्ते कः अर्थः? सा प्रक्रिया वक्तव्या। अंतःकरणं घटादिदेशं प्रति गच्छति इति प्रक्रिया। तत् प्रक्रियानुरोधेन उपाध्योः एकदेशस्थत्वम् उपधेय अभेदप्रयोजकम् इति नियमं स्वीकृत्य विषयचैतन्यञ्च अंतःकरणावच्छिन्नचैतन्यमेव। प्रमातृचैतन्य विषयचैतन्यञ्च पूर्वोक्तप्रकारेण प्रमातृचैतन्यमेव इति प्रमातृचैतन्यस्य एव घटाद्यधिष्ठानतया। अवगतम्? प्रमातृचैतन्ये घटादीनाम् अध्यासः इदानीं लभ्यते। प्रमातृसत्ता एव घटादिसत्ता न अन्या इति सिद्धं घटादेः अपरोक्षत्वम्। अत्र एकः प्रश्नः लभ्यते। चैतन्यम् एकं खलु, तर्हि अनुमित्यादिस्थले वह्न्यादीनामपि प्रत्यक्षत्वं स्यात् खलु इति प्रश्नं करोति। कथम् इदम् उपपादनीयम्? सर्वोऽपि विषयः चैतन्ये अध्यस्तः, तच्च चैतन्यम् एकम्। तथा च वह्निः
अनुमेयः खलु अस्माभिः, सः वह्निः चैतन्ये अध्यस्तः, अन्तःकरणमपि चैतन्ये अध्यस्तम्। तथा सति अवश्यं चै अन्त किम् अधिष्ठानसत्तातिरिक्तसत्ताकत्वाभावः वह्नौ अपि लभ्यते। तथा सति वह्न्यादिविषयस्यापि प्रत्यक्षत्वमेव स्यात् खलु, तर्हि कथं तेषाम् अनुमेयत्वम् इति प्रश्नं करोति। तत्र उत्तरं किं वक्तव्यं, अयि भोः, अत्र चैतन्यस्य स्वाभाविकम् एकत्वं तत्र विषयगतप्रत्यक्षत्वतन्त्रं न, स्वाभाविकम् एकत्वं स्वीकृत्य अयं विषयः न उपपाद्यमानः, परन्तु उपाध्योः एकदेशस्थत्वम् उपधेय अभेदप्रयोजकम् इति औपाधिकं यत् चैतन्यस्य एकत्वम्, एतादृशम् औपाधिकम् एकत्वं स्वीकृत्य विषयस्य स्वाभाविकम् एकत्वं स्वीकृत्य यदि प्रत्यक्षत्वं विषयप्रत्यक्षत्वं त्वया निरूप्यते, तर्हि परोक्षस्थलीन वह्नेः अपि अवश्यं प्रत्यक्षत्वं स्यात्। चैतन्यस्य एकत्वात् अन्तःकरणं यस्मिन् चैतन्ये अध्यस्तं तस्मिन्नेव चैतन्ये वह्निरप्यध्यस्तः इति कृत्वा अवश्यं प्रमाथसत्तातिरिक्तसत्ताकत्वाभावः वह्नौ अपि लभ्यते। तथा सति वह्ने अनुमेय वह्ने अपि प्रत्यक्षत्वापत्ति अवश्यं दुर्वारः। अतः किमुच्यते, स्वाभाविकं चैतन्यस्य एकत्वं यद्वर्तते तादृशम् एकत्वं स्वीकृत्य अत्र प्रत्यक्षत्वं विषयप्रत्यक्षत्वं न निरूप्यमाणं, परन्तु उपाध्योः एकदेशस्थत्वप्रयुक्तं यत् औपाधिकं चैतन्यस्य एकत्वम्, एवमेव वक्तव्यम्, उपाध्योः एकदेशस्थत्वप्रयुक्तं यत् चैतन्यस्य औपाधिकम् एकत्वं, तादृशम् औपाधिकम् एकत्वं स्वीकृत्यैव अत्र विषयप्रत्यक्षत्वम् उपपादनीयम्, अर्थात् प्रमाथसत्तातिरिक्तसत्ताकत्वाभावः विषयेषु उपपादनीयः इति। तथा सति वह्न्यादेः प्रत्यक्षत्वं वारयितुं शक्यते। किमर्थम्? अनुमित्यादिस्थले वह्न्यादिदेशपर्यन्तम् अन्तःकरणस्य गमनं नास्ति। कुतः? तेषां परोक्षत्वात्। अतः तत्र वह्न्यादिदेशपर्यन्तम् अन्तःकरणस्य गमनं न भवति इति कृत्वा वह्न्यादिकं स्वावच्छिन्नचैतन्ये अध्यस्तं, तादृशचैतन्य अभिन्नत्वम् अन्तःकरणावच्छिन्नचैतन्यस्य न भवति। उपाध्योः एकदेशस्थत्वं न लभ्यते इति कृत्वा। एकदेशस्थत्वं कुतः न लभ्यते? अन्तःकरणस्य वह्निदेशपर्यन्तं गमनं न सम्भवति इति कृत्वा। कुतः न सम्भवति वह्निदेशपर्यन्तं गमनम् इत्युक्ते तादृश वह्न्यादेः परोक्षत्वात्, अर्थात् इन्द्रियसन्निकर्षः तेषु भवितुम् इन्द्रियसन्निकृष्टत्वाभावात्। यस्माद् वह्न्यादीनाम् इन्द्रियसन्निकृष्टत्वं नास्ति, तस्मादेव वह्न्यादिदेशपर्यन्तं गमनम् अन्तःकरणस्य न भवति। अत एव उपाध्योः एकदेशस्थत्वं न लभ्यते। उपाध्योः एकदेशस्थत्वाभावादेव वह्न्यवच्छिन्नचैतन्यस्य अन्तःकरणावच्छिन्नचैतन्यस्य च अभेदः न भवति। तत्प्रयुक्त किं प्रमाथसत्तातिरिक्तसत्ताकत्वाभावः वह्न्यादिषु नास्ति इति कृत्वा अवश्यं वह्न्यादीनां प्रत्यक्षत्वं वारयितुं शक्यते। अयमभिप्रायः ग्रन्थकारैः लिख्यते। अनुमित्यादिस्थले तु अन्तःकरणस्य वह्न्यादिदेशनिर्गमन अभावेन अन्तःकरणं वह्न्यादिदेशपर्यन्तं न गच्छति। किमर्थं न गच्छति इत्युक्ते तस्य परोक्षत्वात्, अर्थात् इन्द्रियसन्निकृष्टत्वाभावात्। अनुमित्यादिस्थले तु अन्तःकरणस्य वह्न्यादिदेशनिर्गमन अभावेन वह्न्यवच्छिन्नचैतन्यस्य प्रमातृचैतन्य अनात्मकतया, तत्र अन्तःकरणस्य वह्निदेशपर्यन्तं गमनं नास्ति इति कृत्वा वह्न्यवच्छिन्नचैतन्यस्य अन्तःकरणावच्छिन्नचैतन्यस्य च एकत्वं न सम्भवति। वह्न्यवच्छिन्नचैतन्यस्य प्रमातृचैतन्य अनात्मकतया वह्न्यादिसत्ता प्रमातृसत्तातः भिन्ना। अवगतम्? वह्न्यादिसत्ता प्रमातृसत्तातः भिन्ना इति नातिव्याप्तिः। तत्र अतिव्याप्तिप्रसङ्गः नास्ति, अर्थात् वह्न्यादौ प्रत्यक्षत्वप्रयोजकसमन्वयः न भवति इति एतावता लब्धम्।
बाह्य वस्तूनाम् अनुमेयतास्थले कथं निर्वाहः इति एतावता ग्रन्थकारैः उपपादितम्। तर्हि आन्तरपदार्थ अनुमेयतास्थले कथं निर्वाहः क्रियते? आन्तरपदार्थ अनुमेयतास्थलं नाम पुरुषे धर्मः अस्ति इति अस्माभिः अनुमेयं भवति। अयं धार्मिकः इति प्रत्यक्षेण ज्ञातुं न शक्यते, तत्र अनुमातव्यं भवति। धर्मः प्रत्यक्षयोग्यः पदार्थः नास्ति, धर्मस्य प्रत्यक्षयोग्यपदार्थत्वं नास्ति। तस्मात् सः धर्मः अनुमेयः, शिष्टाचारेण वा अथवा अयं पुरुषः शिष्टः इति कृत्वा वा सः पुरुषः धर्मवान् इति अनुमेयः भवति। अयं पुरुषः धर्मवान् शिष्टत्वात् इत्येवं रूपेण पुरुषे धर्मवत्वम् अनुमेयं भवति। धर्मो वा अधर्मो वा, अयं धार्मिकः इति वा अयम् अधार्मिकः इति वा सर्वम् अस्माभिः अनुमेयं भवति। धर्माधर्मयोः प्रत्यक्षयोग्यत्वं नास्ति इति सर्वेषाम् अयं सम्मतः विषयः। किन्तु इदानीं किं भवति, विषयप्रत्यक्षत्वस्य प्रयोजकम् अस्माभिः किं निरूपितम् एतावता? प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः यदि विषये वर्तते तर्हि सः विषयः प्रत्यक्षः इति खलु एतावता निरूपितम्। तर्हि किं भवति प्रकृते? धर्मः अधर्मः इत्यादिकं सर्वम् अन्तःकरणे वर्तते। अन्तःकरणस्य धर्माः एते सर्वेपि, पुण्यं धर्मः अधर्मः इत्यादिकं सर्वम्, इमे सर्वेपि अवश्यम् अनुमेयाः इति खलु सर्वैः उच्यते। किन्तु इदानीं धर्माधर्मादीनां प्रत्यक्षत्वम् अपि स्यात् इत्यापत्तिः लभ्यते। अनुमेयानां एतेषां प्रत्यक्षत्वापत्तिः स्यात् इत्युक्ते दोषः एव खलु सः। तर्हि तस्य प्रत्यक्षत्वापत्तिः वारणीया। धर्मः अन्तःकरणे वर्तते। इदानीं पश्यन्तु, उपाध्योः एकदेशस्थत्वम् अवश्यमस्ति अत्र। उपाध्योः इत्युक्ते धर्मस्य अन्तःकरणस्य च एकदेशस्थत्वम्। धर्मः अन्तःकरणे वर्तते, अन्तःकरणं तादात्म्येन अन्तःकरणे वर्तते। तथा च उपाध्योः एकदेशस्थत्वं लभ्यते। इदम् उपधेय अभेदप्रयोजकम् इति अस्माभिः पठितम्। तथा सति किं भवति, धर्मावच्छिन्नचैतन्यस्य अन्तःकरणावच्छिन्नचैतन्य एवं न वक्तव्यम्, अन्तःकरणावच्छिन्नचैतन्यस्य धर्मावच्छिन्नचैतन्य अभिन्नत्वं लभ्यते। तर्हि अन्तःकरणावच्छिन्नचैतन्यस्य धर्मावच्छिन्नचैतन्य अभिन्नत्वं यदि भवति तर्हि प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः धर्मेऽप्यस्ति। स्वावच्छिन्ने चैतन्ये धर्मावच्छिन्नचैतन्ये अध्यस्तः धर्मः अन्तःकरणावच्छिन्नचैतन्येऽप्यध्यस्तः इत्युच्यते चैतन्यस्य एकत्वात् प्रागुक्तप्रक्रियानुसारेण। तथा सति प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः एव धर्मे लभ्यते। प्रमातुः या सत्ता अर्थात् अन्तःकरणावच्छिन्नचैतन्यस्य अधिष्ठानभूतस्य या सत्ता सा एव सत्ता तत्र अध्यस्तस्य धर्मस्यापि। तस्मात् प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः धर्मे लभ्यते। तर्हि धर्मस्यापि प्रत्यक्षत्वापत्तिः दुर्वारा। प्रत्यक्षत्वं वारयितुं न शक्यते, यतोहि विषयप्रत्यक्षत्वप्रयोजकं तत्र अवश्यं समन्वयति। एवमेव अधर्मस्यापि, अधर्मोऽप्यनुमेयः इति मया उक्तं। सः प्रत्यक्षयोग्यो न। किन्तु इदानीं वेदान्तमतानुसारं पश्यामश्चेत् अवश्यं तत्रापि प्रत्यक्षत्वप्रयोजकम् अन्वेति। कथम् अन्वेति? अधर्मः अन्तःकरणे वर्तते, अन्तःकरणं तादात्म्येन अन्तःकरणे अस्ति। तथा सति उपाध्योः एकदेशस्थत्वं लब्धम्। उपाध्योः एकदेशस्थत्वम् उपधेय अभेदप्रयोजकम्। अर्थात् धर्मावच्छिन्नचैतन्यस्य अन्तःकरणावच्छिन्नचैतन्यस्य च एकत्वं जातम्, अभेदः जातः, अर्थात् एकत्वं जातम्। तर्हि स्वावच्छिन्नचैतन्ये अध्यस्तः अधर्मः अन्तःकरणावच्छिन्नचैतन्येऽप्यध्यस्तः इत्युच्यते। तथा च अधिष्ठानसत्तातिरिक्तसत्ताकत्वाभावः अधर्मेऽप्यस्ति। अधिष्ठानस्य अर्थात् अन्तःकरणावच्छिन्नचैतन्यस्य या सत्ता सा एव सत्ता अधर्मस्यापि, तदतिरिक्तसत्ता तत्र नास्ति।
इति कृत्वा प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः अधर्मेऽपि लभ्यते इति कृत्वा अधर्मे अपि विषयगतप्रत्यक्षत्वप्रयोजकस्य समन्वयः भवति। तस्मात् अधर्मस्यापि प्रत्यक्षत्वापत्तिः। धर्माधर्मयोः अनुमेयत्वं खलु उच्यते, किन्तु प्रकृते एवं यदि भवद्भिः विषयगतप्रत्यक्षत्वप्रयोजकं निरूप्यते तर्हि धर्माधर्मयोः प्रत्यक्षत्वापत्तिः दुर्वारा खलु इति पूर्वपक्षी शङ्कते। पंक्तिं पठामि। ननु एवमपि धर्माधर्मादिगोचर अनुमित्यादि स्थले, धर्माधर्मादिगोचर अनुमितिः इत्युक्ते धर्माधर्मादि विषयिणी अनुमितिः, गोचर शब्दस्य विषयत्वम् अर्थः। तथा च धर्माधर्मादि विषयिणी अनुमितिः, अयं धार्मिकः अयम् अधार्मिकः इत्याकारिका अनुमितिः। अस्मिन् स्थले धर्माधर्मयोः प्रत्यक्षत्वापत्तिः। कथं प्रत्यक्षत्वापत्तिः? उक्तमस्ति, पङ्क्तौ विद्यमानं पठामि। धर्मावच्छिन्न चैतन्यस्य प्रमातृचैतन्य अभिन्नतया धर्मादिसत्तायाः प्रमातृसत्ता अनतिरेकादिति चेत्, तथा च धर्माधर्मयोः अपि प्रत्यक्षत्वापत्तिः खलु इति प्रश्नः। न, योग्यत्वस्यापि विषयविशेषणत्वात्। योग्यत्वम् इत्यपि विषयविशेषणं देयम्। तर्हि विषयस्य प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः इत्येतावद्मात्रं विषयप्रत्यक्षत्वप्रयोजकं न। तत्र योग्यत्वं विषये विशेषणं देयम्। तथा च किं भवति? योग्यविषयस्य प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः, योग्यविषयस्य प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः एव विषयगतप्रत्यक्षत्वप्रयोजकम्। इदानीं धर्माधर्मयोः प्रत्यक्षत्वापत्तिः वारयितुं शक्यते। कथम्? धर्मे अधर्मे च प्रमातृसत्तातिरिक्तसत्ताकत्वाभावस्य सत्त्वेपि तत्र योग्यत्वं नास्ति, विषये योग्यत्वं नास्ति इति कृत्वा योग्यविषयस्य प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः एव अत्र प्रत्यक्षत्वप्रयोजकम्। तस्मात् धर्माधर्मयोः प्रत्यक्षत्वापत्तिः वारयितुं शक्यते। योग्यत्वस्यापि विषयविशेषणत्वात्। इदं च योग्यत्वं नाम किम् इति गतकक्षायां भवद्भिः पठितं स्यात्। परफलकल्प्यस्वभाव एव शरणम् इत्यादि रूपेण। योग्यत्वम् अत्र अस्ति नास्ति इत्यत्र नियामकं तदेव। इन्द्रियेण गृहीतुं शक्यते इति सुलभेन कथयितुं शक्यते। यत् इन्द्रियेण गृहीतुं शक्यं तद् योग्यम्, यत् इन्द्रियेण ज्ञातुं न शक्यते तदयोग्यम् इति सुलभेन अवगन्तव्यं चेत् एवं वक्तुं शक्यते। इदानीं पुनः अत्रैव सुलभः अपरः प्रश्नः। रूपी घटः इत्यादि स्थले रूपस्य खलु प्रत्यक्षत्वं विवक्षितं, किन्तु परिणामादीनामपि प्रत्यक्षत्वं स्यात् इति अधुना अत्रैव अपरः लघुप्रश्नः वर्तते। कथं भवति? उपपादयामि। विशिष्टं किञ्चित् द्रव्यं, नानागुणविशिष्टं किञ्चित् द्रव्यम्, अर्थात् रूपं, रसः, गन्धः, परिमाणम् इत्यादिकं सर्वम् एकस्मिन् द्रव्ये अस्ति इति मन्यामहे। रूपं परिमाणं च प्रकृते स्वीकुर्मः। रूपविशिष्टतया यदा अहं घटं पश्यामि तदानीं परिणामवैशिष्ट्येन तस्य घटस्य प्रत्यक्षत्वं मम न सम्भवति। इदं च सर्वत्रापि प्रसिद्धमस्ति। परिणामविशिष्टतया यदा अहं घटं पश्यामि तदानीम् अयं घटः रूपविशिष्टतया मया ज्ञातुं न शक्यते। तस्मात् एकगुणवैशिष्ट्येन एकस्य घटस्य द्रव्यस्य प्रत्यक्षत्वं कथयितुं शक्यते, अपरगुणवैशिष्ट्येन
परं मया कथनीयं भवति इति स्थितिः सर्वत्र वर्तते। किन्तु इदानीं किं जातमस्ति पश्यन्तु, अन्तःकरणं यदा चक्षुरादिद्वारा घटादिदेशं गच्छति तत्र उपाध्योः एकदेशस्थत्वम् इत्यादि क्रमानुसारेण घटस्य प्रत्यक्षत्वं सम्भवति, तर्केषु नास्ति। तत्रैव रूपमपि भवति खलु, रूपमपि भवति। तथा च इदानीं किं जातं, रूपस्य मम इदानीं प्रत्यक्षत्वं सम्भवति। उपाध्योः एकदेशस्थत्वम् उपधेय अभेदप्रयोजकम् इति नियमानुसारेण रूपावच्छिन्नचैतन्यस्य अन्तःकरणावच्छिन्नचैतन्यस्य च अभिन्नत्वं सम्भवति। तथा सति रूपस्य प्रत्यक्षत्वम् अधुना मम जायते। रूपावच्छिन्नचैतन्यस्य अन्तःकरणावच्छिन्नचैतन्यस्य च अभिन्नत्वात् रूपस्य प्रत्यक्षत्वं सम्भवति। किन्तु तदभिन्नाभिन्नस्य तदभिन्नत्वम् इति न्यायः मुक्तावल्यां प्रसिद्धः खलु। तदनुरोधेन पश्यामश्चेत् परिणामस्यापि अधुना प्रत्यक्षत्वापत्तिः। कथं? रूपं परिमाणञ्च उभयं घटदेशे वर्तते। रूपं परिमाणञ्च उभयं घटदेशे वर्तते। उपाध्योः एकदेशस्थत्वमस्ति, रूपपरिमाणयोः घटदेशस्थत्वमस्ति। तथा सति रूपावच्छिन्नचैतन्यस्य परिणामावच्छिन्नचैतन्यस्य च अभिन्नत्वं लभ्यते। अन्तःकरणावच्छिन्नचैतन्यस्य रूपावच्छिन्नचैतन्येन सह अभिन्नत्वे अवश्यं परिणामावच्छिन्नचैतन्येन सहापि अभिन्नत्वं स्यादेव। तदभिन्नाभिन्नस्य तदभिन्नत्वम् इति नियमेन का अर्थः? तेन अभिन्नं तदभिन्नं, तदभिन्नेन यदभिन्नं तत् तदभिन्नाभिन्नं, तेन सह अभिन्नत्वम् इति अभिप्रायः। प्रथमतत्पदेन अन्तःकरणावच्छिन्नं चैतन्यं स्वीकुर्वन्तु। अन्तःकरणावच्छिन्नचैतन्येन सह रूपावच्छिन्नचैतन्यस्य अभिन्नत्वमस्ति। रूपावच्छिन्नचैतन्यस्य परिणामावच्छिन्नचैतन्येन सह अभिन्नत्वं यदि अस्ति तर्हि अवश्यं परिणामावच्छिन्नचैतन्यस्य अन्तःकरणावच्छिन्नचैतन्येन सह अभिन्नः स्वतः सिद्ध्यति, अनेनैव सिद्ध्यति। तर्हि रूपप्रत्यक्षकाले परिणामस्यापि प्रत्यक्षत्वं सम्भवति। कथम् उपपादनीयम्? अन्तःकरणावच्छिन्नचैतन्यस्य रूपावच्छिन्नचैतन्यस्य अभिन्नत्वं लब्धम् इति कृत्वा रूपम् अन्तःकरणावच्छिन्नचैतन्ये अध्यस्तं, तथा च रूपे प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः लभ्यते। रूपं यथा अन्तःकरणावच्छिन्नचैतन्ये अध्यस्तं तदानीमेव चैतन्यस्य एकत्वादेव परिणामस्यापि अन्तःकरणावच्छिन्नचैतन्ये अध्यासः वर्तते। एकक्षणम्। रूपं यदा अन्तःकरणावच्छिन्नचैतन्ये अध्यस्तं तदानीमेव परिणामस्यापि अन्तःकरणावच्छिन्नचैतन्ये अध्यासः वर्तते। किमर्थम् अध्यासः वर्तते? यतोहि अन्तःकरणावच्छिन्नचैतन्यस्य परिणामावच्छिन्नचैतन्यस्य च अभिन्नत्वात्। कथम् अनयोः अभिन्नत्वं लब्धम्? यस्मात् कारणात् रूपावच्छिन्नचैतन्येन सह परिणामावच्छिन्नचैतन्यस्य अभिन्नत्वम् उपाध्योः एकदेशस्थत्वात्, तस्मादेव रूपावच्छिन्नचैतन्येन सह अन्तःकरणावच्छिन्नचैतन्यस्य अभिन्नत्वमस्तीति कृत्वा परिणामावच्छिन्नचैतन्येन सह अपि अवश्यम् अन्तःकरणावच्छिन्नचैतन्यस्य अभिन्नत्वं लभ्यते। तर्हि रूपं यदा अन्तःकरणावच्छिन्नचैतन्ये अध्यस्तम् अस्यां दशायामेव परिणामः अपि अन्तःकरणावच्छिन्नचैतन्ये अध्यस्तम्। परिणामः न परिमाणम् इति वक्तव्यं। परिमाणम् अपि अन्तःकरणावच्छिन्नचैतन्ये अध्यस्तम् इति उच्यते। तथा सति रूपस्य प्रत्यक्षत्वकाले
परिमाणस्यापि प्रत्यक्षत्वापत्तिः। मया दोषेण परिणामः इति प्रयुज्यते, परिमाणम् इति प्रयोक्तव्यं। तथा सति रूपस्य प्रत्यक्षकाले परिमाणस्यापि प्रत्यक्षत्वापत्तिः, अयं दोषः स्यात्। अर्थात रूपे यथा प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः लभ्यते, तद्वत् परिमाणे अपि प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः लभ्यते। तस्मात् रूपप्रत्यक्षकाले परिमाणस्यापि प्रत्यक्षत्वापत्तिः इति दोषः आपाद्यते। एकवृत्तिकाले एकस्य प्रत्यक्षत्वम् अपरस्य नास्ति इति कृत्वा अयं क्लेशः जातः। पंक्तिं पठामि। ननु एवमपि रूपी घटः इति प्रत्यक्षस्थले घटगतपरिमाणादेः प्रत्यक्षत्वापत्तिः। रूपी प्रत्यक्षकाले रूपप्रत्यक्षकाले घटगत परिणामादेः प्रत्यक्षत्वापत्तिः इत्यापादनम्। कथं परिमाणस्य प्रत्यक्षत्वं स्वयं ग्रन्थकारः उपपादयन्ति। रूपावच्छिन्न चैतन्यस्य परिमाणाद्यवच्छिन्न चैतन्यस्य च एकतया, रूपावच्छिन्न चैतन्यस्य परिमाणावच्छिन्न चैतन्यस्य च एकत्वं कथं लभ्यते? अस्मिन् काले नियमः स्मर्तव्यः। उपाध्योः एकदेशस्थत्वम् उपधेय अभेद प्रयोजकम् इति। उपाध्योः रूपपरिमाणयोः एकदेशस्थत्वं वर्तते, घटदेशस्थत्वं वर्तते। तस्मात् तदवच्छिन्न चैतन्ययोः एकदेश अभेदः भवति। अर्थात् रूपावच्छिन्न चैतन्यस्य परिमाणावच्छिन्न चैतन्यस्य च एकत्वं लभ्यते। तद् लिखन्ति, पश्यन्तु। रूपावच्छिन्न चैतन्यस्य परिमाणाद्यवच्छिन्न चैतन्यस्य च एकतया रूपावच्छिन्न चैतन्यस्य प्रमातृचैतन्य अभेदे। रूपावच्छिन्न चैतन्यस्य प्रमातृचैतन्याभेदः कथं भवति इत्युक्ते यदा अन्तःकरणं रूपदेशं प्रति गच्छति तदानीं रूपावच्छिन्नचैतन्यस्य प्रमातृचैतन्याभिन्नत्वं लभ्यते। प्रमातृचैतन्य अभेदे परिमाणाद्यवच्छिन्नचैतन्यस्यापि प्रमात्रभिन्नतया तद्दशायां परिमाणाद्यवच्छिन्नचैतन्यस्यापि प्रमात्रभिन्नत्वं लभ्यते। अर्थात् अन्तःकरणावच्छिन्नचैतन्याभिन्नत्वं लभ्यते। तथा सति परिमाणादिसत्तायाः प्रमातृसत्ता अतिरिक्तसत्ताकत्वाभावात् इति चेत् तथा सति परिमाणस्यापि प्रत्यक्षत्वापत्तिः खलु इति प्रश्नकर्तुः आशयः। सर्वैः अवगतम् इति चिन्तयामि। अयं प्रश्नः सर्वैः अवगतः खलु? तत्र उत्तरं वक्तव्यम्। एतावता प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः इति मात्रं प्रत्यक्षत्वप्रयोजकम् इत्युक्तं। तत्र विषये योग्यत्वम् इत्यपि एकं विशेषणं दत्तम्। इदानीं किं कर्तव्यं? प्रमातरि एकं विशेषणं दीयते। किं तद्विशेषणं? तत्तदाकारवृत्त्युपहितत्वम्। तत्तदाकारवृत्त्युपहितत्वं प्रमातरि विशेषणम्। तथा सति प्रत्यक्षत्वप्रयोजकं किं भवति? तत्तदाकारवृत्त्युपहित प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः। योग्यविषयस्य तत्तदाकारवृत्त्युपहित प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः एव विषयस्य प्रत्यक्षत्वं नाम। पुनः कथयामि। योग्यविषयस्य तत्तदाकारवृत्त्युपहित प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः एव विषयस्य प्रत्यक्षत्वम्। इदानीं पूर्वोक्तदोष इदानीं वारयितुं शक्यते। इदानीं किं कृतं? प्रमातरि तत्तदाकारवृत्त्युपहितत्वविशेषणं दत्तं। तावदेव कृतम्। इदानीं दोषः वारयितुं शक्यते। अर्थात् रूपाकारवृत्तिदशायां परिमाणाद्याकारवृत्तिर्न भवति। रूपाकारवृत्तिदशायां परिमाणाद्याकारवृत्तिर्न भवति। परिमाणाद्याकारवृत्तिदशायां रूपाकारवृत्तिर्न भवति।
एकस्मिन् काले एकाकारावृत्तिः केवलं भवति। इदानीं पश्यन्तु, रूपाकारवृत्तिदशायां परिमाणाकारवृत्तिर्न भवति इति मया उक्तं। तस्मादेव रूपे केवलं समन्वयः भवति। तत्तदाकारवृत्त्युपहितप्रमातृसत्तातिरिक्तसत्ताकत्वाभावः रूपे एव अस्ति। अर्थात् स्वाकारवृत्त्युपहितत्वम् इति वा कथयामः। तत् पदेन अर्थात् इदानीं रूपं स्वीकुर्मः। तथा सति किं भवति, स्वं तत् नाम रूपं, रूपाकारवृत्त्युपहितप्रमाता तादृशरूपाकारवृत्त्युपहितप्रमातृसत्तातिरिक्तसत्ताकत्वाभावः रूपे केवलम् अस्ति, परिमाणे नास्ति। परिमाणे चेत् किं वक्तव्यं, परिमाणाकारवृत्त्युपहितप्रमातृसत्तातिरिक्तसत्ताकत्वाभावः इति वक्तव्यम्। तस्मात् इदानीं रूपी घटः इत्यस्मिन् काले रूपस्य प्रत्यक्षकाले परिमाणस्यापि प्रत्यक्षत्वं वारयितुं शक्यते। कुतः वारयितुं शक्यते, प्रमातरि तत्तदाकारवृत्त्युपहितत्वस्य विशेषितत्वात्। अर्थात् रूपाकारवृत्तिदशायां परिमाणाकारवृत्तिर्न भवति इति कृत्वा रूपाकारवृत्त्युपहितप्रमातृसत्तातिरिक्तसत्ताकत्वाभावः रूपे लभ्यते, परिमाणे न लभ्यते। परिमाणे चेत् परिमाणस्य प्रत्यक्षत्वं चेत् परिमाणाकारवृत्त्युपहितप्रमातृसत्तातिरिक्तसत्ताकत्वाभावः इदं परिमाणे अस्ति। तस्मात् रूपप्रत्यक्षकाले रूपाकारावृत्तिर्भवति, परिमाणप्रत्यक्षकाले परिमाणाकारावृत्तिर्भवति इति कृत्वा तत्तदाकारवृत्त्युपहितत्वस्य प्रमातरिविशेषणं दत्तम् इति कृत्वा इदानीं रूपप्रत्यक्षकाले परिमाणस्यापि प्रत्यक्षत्वं वारयितुं शक्यते। यद्यपि रूपावच्छिन्नचैतन्यस्य परिमाणावच्छिन्नचैतन्यस्य च अभेदः वर्तते, तथापि परिमाणस्य प्रत्यक्षत्वं रूपप्रत्यक्षकाले न भवति। कुतः, प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः स्यान्नाम, किन्तु तत्तदाकारवृत्त्युपहितत्वघटितप्रमातृसत्तातिरिक्तसत्ताकत्वाभावः तत्र परिमाणे नास्ति। तस्मादेव परिमाणस्य प्रत्यक्षत्वं वारयितुं शक्यते। पङ्क्तिं पठामि। तत्तदाकारवृत्त्युपहितत्वस्यापि प्रमातृविशेषणत्वात् रूपाकारवृत्तिदशायां परिमाणाद्याकारवृत्त्यभावेन, रूपाकारावृत्तिर्यदा भवति तदानीं परिमाणाद्याकारवृत्तिर्न भवति। रूपाकारवृत्तिदशायां परिमाणाद्याकारवृत्त्यभावेन परिमाणाद्याकारवृत्त्युपहितप्रमातृचैतन्य अभिन्नसत्ताकत्व अभावेन अतिव्याप्त्यभावात्। स्पष्टं खलु। रूपाकारवृत्तिदशायां परिमाणाद्याकारवृत्त्यभावेन परिमाणाद्याकारवृत्त्युपहितप्रमातृचैतन्य अभिन्नसत्ताकत्वाभावेन परिमाणे अतिव्याप्तिर्नास्ति। अर्थात् प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः परिमाणे नास्ति, रूपे एव अस्ति रूपाकारवृत्तिदशायां। तस्मात् परिमाणस्य प्रत्यक्षत्वं वारयितुं शक्यते। तथा चेतावता विषयगतप्रत्यक्षत्वप्रयोजकं किं लब्धम् इत्युक्ते, तत्तदाकारवृत्त्युपहित प्रमातृसत्ता योग्यविषयस्य तत्तदाकारवृत्त्युपहितप्रमातृसत्तातिरिक्तसत्ताकत्वाभावः। इदं विषयगतप्रत्यक्षत्वप्रयोजकम् इति एतावत्पर्यन्तं जातम्। एकः भागः अत्र एतावता समाप्तः। इतः परं वृत्तौ अव्याप्तिः इत्यग्रिमः विषयः आरभ्यते। किञ्चित् कालं स्वीकृत्य ततः परं पुनः अग्रिमभागस्य आरम्भं कुर्मः। कश्चन प्रश्नं पृष्टवान् अत्र आशुतोष सिंह इति दृश्यते। पठामि एकक्षणम्। अपेक्षते चेत् अहं पठामि। आमां, मम कृते तत् प्रश्नं सेण्ड् कुर्वन्ति वा? न, अहं पठामि। घटपरिमाणं
घटपरिमाणदशायां अतिव्याप्तिवारणाय योग्यत्वविशेषदलम् एव किं न पर्याप्तं परिमाणस्य इत्युक्ते चक्षुरिन्द्रियद्वारा इति प्रत्यक्षयोग्यत्वं नास्ति किल इति प्रश्नः। न तत्र योग्यत्वमस्ति, प्रश्नः समीचीनः। अर्थात् योग्यत्वदलेनैव इदं वारयितुं शक्यते खलु, तर्हि किमर्थं तत्तदाकारवृत्त्युपहितत्वं दलं देयम् इति तत्र प्रश्नः वर्तते खलु। समीचीनं। योग्यत्वदलेन इदं वारयितुं न शक्यते। किमर्थं? प्रत्यक्षयोग्यत्वं यथा रूपस्य तद्वत् परिमाणस्याप्यस्ति। योग्यत्वम् उभयोः अपि अस्ति। धर्माधर्मादिस्थले किं जातं? प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः तत्र वर्तते, किन्तु योग्यत्वं नास्ति। प्रमातृसत्तातिरिक्तसत्ताकत्वाभावस्य सत्त्वेपि योग्यत्वं नास्ति इति कृत्वा वारयितुं शक्यते। चक्षुरिन्द्रियेण ज्ञातुं न शक्य इन्द्रियेण चक्षुरिन्द्रियेण इति न, इन्द्रियेण ज्ञातुं न शक्यते धर्मः इति कृत्वा। किन्तु परिमाणस्य परिमाणम् इन्द्रियेण ज्ञातुं शक्नुमः वयं। तत्र परिमाणे योग्यत्वमस्ति, योग्यत्वं नास्ति इति नोक्तं। यथा रूपे योग्यत्वमस्ति तद्वत् परिमाणेऽपि योग्यत्वमस्ति। प्रत्यक्षयोग्यत्वम् उभयत्राप्यस्ति इति कृत्वा प्रमातृसत्तातिरिक्त योग्यविषयस्य प्रमातृसत्तातिरिक्तसत्ताकत्वाभावः रूपेऽपि लभ्यते, परिमाणेऽपि लभ्यते। तस्मात् अतिव्याप्ति तदवस्था। तत्तदाकारवृत्त्युपहितत्वम् इति विशेषणम् अवश्यं देयं। तदानीं वारयितुं शक्यते। अन्तरात्मा रचूर् इति कश्चित् पृच्छति, उपहितत्वं नाम किं महोदय इति। उपहितत्वम् इत्यस्य सहितत्वम् इति आशयः। तत्तदाकारवृत्तिसहित अथवा तत्तदाकारवृत्तिविशिष्टा। उपहितत्वम् इत्यस्य सहितत्वम् इति आशयः। किं रूपाकारवृत्तिसहितः प्रमाता भवति। यदा प्रमाता रूपाकारवृत्तिसहितः तदानीं रूपस्य प्रत्यक्षत्वं सम्भवति। यदा प्रमाता परिमाणाकारवृत्तिसहितः तदानीं परिमाणस्य प्रत्यक्षत्वं। घटाकारवृत्तिसहितस्य प्रमातुः घटस्य प्रत्यक्षत्वं, पटाकारवृत्तिसहितस्य प्रमातुः पटस्य प्रत्यक्षत्वम्। अतः उपहितत्वम् इत्यस्य सहितत्वम् इति आशयः। विद्याधरः इति कश्चित् सत्ताशब्दस्य अस्तित्वम् इति अर्थः वा उत व्यावहारिकादिसत्ता वा इति पृच्छति। तत्र सत्ता इत्युक्ते जातिः इति नैयायिकानां प्रसिद्धिः। जातिः इति कथ्यते खलु नैयायिकैः। सत्ता सा सत्ता न विवक्षिता। एकसत्तावादः इति सिद्धान्तलेशसङ्ग्रहे आगच्छति। अर्थात् त्रिविधसत्ता अङ्गीक्रियते खलु। किं प्रातिभासिकी सत्ता, व्यावहारिकी सत्ता, पारमार्थिकी सत्ता। सा अत्र न विवक्षिता, एकसत्तावादः इत्यस्ति। अर्थात् अधिष्ठानस्य सत्ता स एव वस्तुत्वम् इति अभिप्रायः कथयितुं शक्यते। वस्तुत्वं, स्थितिः, सम्यक् स्थितिः इति कथयितुं शक्यते। चैतन्यस्वरूपा सत्ता। घटः सन् इत्यादि व्यवहारे सन् इति शब्देन यत् सत्त्वम् उच्यते तत् सत्त्वं चैतन्यस्यैव इति एकः पक्षः वर्तते। तत् पक्षम् अवलम्ब्य अत्र ग्रन्थः रचितः। त्रिविधसत्ताभिप्रायेण अत्र नास्ति। तथा सति अधिष्ठानसत्तापेक्षे अतिरिक्तसत्ता घटे लभ्यते। तत्र व्यावहारिकी सत्ता, अत्र पारमार्थिकी सत्ता अस्ति इति कृत्वा इदं न विवक्षितम्। एकसत्तावादः इत्यस्ति। अर्थात् अधिष्ठानस्य या सत्ता सा एव सत्ता आरोपितस्यापि इति तदवलम्ब्य अयं विषयः वर्तते। स्वरूपम् इत्यादि। अन्तिमः प्रश्नः प्रवीण महोदयः पृच्छति, रूपस्य प्रत्यक्षत्वे परिमाणस्य अपि प्रत्यक्षत्वं भवत्येव, अतः तस्य प्रत्यक्षत्वं कुतः निवार्यते? एककाले एका एव वृत्तिः इति नियमः कथम् अङ्गीकृतम्? अपरः अपि प्रश्नः आशुतोष महोदयेन पृष्टं, पुनः पृच्छामि। अधुना पृष्टं। तदपि पृच्छामि वा, अस्य उत्तरं वदन्ति वा प्रथमम्? आमाम्, अस्य उत्तरं वदामि। न, रूपस्य यदा प्रत्यक्षत्वम् एकस्मिन् काले एका वृत्तिरित्येव नियमः अस्ति। सर्वैः इदम् अङ्गीकृतमस्ति। एकस्मिन् काले एका वृत्तिः,
बहवः वृत्तयः न सम्भवन्ति। तस्मात् कारणात् अस्य नियमस्यैव सत्त्वात् रूपाकारवृत्तिदशायां परिमाणाकारवृत्तिर्न भवत्येव। एकस्मिन् काले एका वृत्तिः, अग्रिमे क्षणे अग्रिमा वृत्तिः। अग्रिमः प्रश्नः। आशुतोष महोदयः पुनः पृच्छति, धर्मादिस्थले तत्तदाकार इति दलं पर्याप्तं किल, तत्र योग्यत्वस्य किम् अवश्यत्वम्? न, धर्मादिस्थले तत्तदाकारवृत्त्युपहितत्वम् इति कथं कथयितुं शक्यते? कथं धर्मस्य न योग्यत्वं, यतोहि तत्र तत्तदाकारवृत्त्युपहितत्वं कथयामश्चेदपि धर्मस्य प्रत्यक्षत्वमेव लभ्यते खलु। अस्माभिः किं कर्तव्यमस्ति इति चिन्तनीयम्। अस्माभिः धर्मादेः प्रत्यक्षत्वं वारणीयमस्ति। धर्मः न प्रत्यक्षः परन्तु अनुमेयः इति कथनीयम्। धर्माकारवृत्तिपहितप्रमादसत्तातिरिक्तसत्ताकत्वाभावं भवानी तत्र योजयति, तर्हि धर्मस्य प्रत्यक्षत्वमेव लब्धम्। अतः योग्यत्वदलेन तद् वारणीयमस्ति। एतावन्तः एव प्रश्नाः। अधुना निमेषाः विरामः शक्यते। एवमेव 5 निमेषेभ्यः परं वयं मिलामः। एवम्।